बाणत्वं वृषभत्वमर्धवपुषा भार्यात्वमार्यापते घोणित्वं सखिता मृदङ्गवहता चेत्यादिरूपं दधौ त्वत्पादे नयनार्पणञ्च कृतवांस्त्वद्देहभागो हरिः पूज्यात् पूज्यतरः स एव हि न चेत्को वा तदन्योऽधिकः। बाणत्वं वृषभत्वं भमः प्रणः बाणत्वं वृषभत्वं because of sandhi anuswara changes to the nasal of va. Ardhavapusha is a compound word dhamah pranah वृषभत्वम अर्धवपुषा भार्यात्वम भमः प्रणः आर्यापते is a compound word भार्यात्वम आर्यापते घोणित्वम घमः प्रणः सखिता खमः प्रणः मृदंगवहता is a compound word च इत्यादि चेत्यादि because of sandhi रूपम दधौ second धास महाप्रणः बाणत्वं वृषभत्वम अर्धवपुषा भार्यात्वम आर्यापते घोणित्वं सखिता मृदंगवहता चेत्यादि रूपं दधौ त्वत्पादे is a compound word नयनार्पणम is a compound word च नयनार्पणञ्च because of sandhi कृतवान् त्वद्देहभागः is a compound word bhamah pranah कृतवांस्त्वद्देहभागः because of sandhi त्वद्देहभागः becomes त्वद्देहभागो because of sandhi हरिः पूज्यात् पूज्यतरः visarga changes to su there saha पूज्यतरः सह because of sandhi saha visarga is dropped eva so sa eva because of sandhi hi na chet kaha becomes ko because of sandhi va tat changes to d because of sandhi anyah tadanyah adhikah dhamah pranah तदन्योऽधिकः because of sandhi त्वत्पादे नयनार्पणञ्च कृतवांस्त्वद्देहभागो हरिः पूज्यात् पूज्यतरः स एव हि न चेत् को वा तदन्योऽधिकः। बाणत्वं वृषभत्वमर्धवपुषा भार्यात्वमार्यापते घोणित्वं सखिता मृदङ्गवहता चेत्यादिरूपं दधौ त्वत्पादे नयनार्पणञ्च कृतवांस्त्वद्देहभागो हरिः पूज्यात् पूज्यतरः स एव हि न चेत् को वा तदन्योऽधिकः। जनन मृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं साम्बमीशं भजन्ते य इह परमसौख्यन्ते हि धन्या लभन्ते। जनन मृतियुतानां is a compound word सेवया देवतानां न भवति भमः प्रणः सुखलेशः is a compound word खास महाप्रणः विसर्ग changes to su there संशयः सुखलेशः संशयः because of sandhi संशयः becomes संशयो because of sandhi न अस्ति नास्ति because of sandhi तत्र जनन मृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिम is a compound word amritarupam is a compound word ajanim amritarupam sambam is a compound word isham sambamisham
bhajante, bhamah pranah, ye, the a in the ye is dropped, so it becomes ya. Iha, so ya iha because of sandhi. Paramasaukyam is a compound word, khamah pranah, te. Paramasaukyante because of sandhi, anuswara changes to nu there. Hi dhanyaha, dhamah pranah, visarga is dropped because of sandhi. Labhante, bhamah pranah, dhanya labhante because of sandhi. Ajani mamrita roopam sambamisham bhajante ya iha paramasaukyante hi dhanya labhante. जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र. अजनिममृतरूपं साम्बमीशं भजन्ते य इह परमसौख्यं ते हि धन्या लभन्ते.